ମଲେଶ୍ୱରୀ ମା ପୀଠରେ। ଆଉ ଏଠି ଯଜ୍ଞ ଚାଲିଛି, ଦେଖିପାରୁଥିବେ। ଆଜି ଯଜ୍ଞ ଦେଖିବାକୁ ଆସିଛି, ତ ଦେହ ଖରାପ ଥିଲା, ମୁଁ ଆସିପାରୁନଥିଲି। योगेश्वराय ॐ नमः शत्रुरसकारेभ्यो नमो नमः गुलालेभ्यः कर्मारेभ्यो नमो नमो निखादेभ्यः पुंरिष्ठेभ्यो नमो नमः। ଏଇ ଦେଖନ୍ତୁ, ଆମ ଗ୍ରାମ ଦେବତା ମା କୁଲେଶ୍ୱରୀ ଦେବୀ। ଆଉ ଏଠି ତାଙ୍କ ଯଜ୍ଞ ଚାଲିଛି, ଆଳତି ହୋମ ଚାଲିଛି। ଭଗାୟ ଚ ରୁଦ୍ରାୟ ଚ ନମଃ ସର୍ବାୟ कुर्माणाय चाधिघ्नते च नम आगिरते च प्रहिरते च नमः दिगुभो धनुषो नमो वः नमो वः गिरिगेभ्यो देवानाकुम्भयेभ्यो नमो विष्णुगेभ्यो नमो विष्णुगेभ्यो नम आरम्भतेभ्यः स्वाहायं योगेश्वराय। ଆଉ ଇଏ ଆମ କୁଲେଶ୍ୱର ମହାଦେବ ମନ୍ଦିର ଦେଖିପାରୁଥିବେ। ଏଇ ଦେଖିପାରୁଥିବେ, ଆମ ମହାଦେବ ମନ୍ଦିର କେମିତି ସଜା ହେଇଛି ଯଜ୍ଞ ପାଇଁ। ତ ଏଇଟା ବଢ଼ିଆ ଲାଗୁଛି। ଏଠି ପବନ ମଧ୍ୟ ବହୁଛି, କିଛି ଶୁଭା ହଉନି ସାଉଣ୍ଡ ଯେହେତୁ। ବଢ଼ିଆ ଇଏ, ବଢ଼ିଆ ଥଣ୍ଡା ପବନ ହଉଛି। ମୁଁ ଆଉ ଗୋଟେ ଭିଡ଼ିଓରେ ମୁଁ ଦେଖେଇବି ସବୁ ଭିଡ଼ିଓ। योगेश्वराय सहस्रासि सहस्रशो बाहुसमहितयः तासामीशानो भगवः पराचीनामुखाकृति। स्वाहायं योगेश्वराय। संख्याता सहस्राणि शीर्ष अधिभूम्य योजनेव खण्डानि तन्नमसि। स्वाहायं योगेश्वराय। ओमस्मिन् महचरणविन्दरिक्षे भवा अधिलेखावसहस्रयो। स्वाहायं योगेश्वराय। ॐ सद्योजातं प्रपद्यामि। नमः भवे भवे नाति भवे भवस्वमां भवोद्भवाय नमः। स्वाहायं योगेश्वराय। स्वाहायं योगेश्वराय। स्वाहायं योगेश्वराय। प्रशमे प्रयतिश्रमे प्रसिद्धिश्रमे ॐ प्राणशमे पानशमे व्यानशमे सुशमे चितं च आधीनानि च मे थीनि च मे परोगुखि च मे शरीराणि च म आयुश्च मे जराश्च मे जनेन गुणवन्ताम्। च मे प्रथिमा च मे वर्खिमा च मे द्राघिमा च मे जगत् च मे धनं च मे विषं च मे महश्च मे क्रीडा च मे बोध च मे जातं च मे जनिक्षमाणं च मे शुक्लं च मे सुकृतं च मे जनेन गुणवन्ताम्। स्वाहायं योगेश्वराय। नाय नमः। स्वाहायं योगेश्वराय। ॐ अघोरेभ्यो अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। स्वाहायं योगेश्वराय। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। योजनेव धन्वान् तनमसि। स्वाहायं योगेश्वराय। देवाः सुतिकण्ठाः स्रवा अधः क्षमाचरः देखागुंसहस्रयोजनेव धन्वान् तनमसि। स्वाहायं योगेश्वराय। वृक्षेषु सुपिञ्जराणि देखागुंसहस्रयोजनेव धन्वान् तनमसि। स्वाहायं योगेश्वराय। भूतानां योगेश्वराय। भूराय स्वाहाय योगेश्वराय।